इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः गणेश हेगडे आदौ मुख्यवार्ताः प्रधानमन्त्रिणा तथा भाजपादलस्य वरिष्ठनेत्रा श्रीनरेन्द्रमोदिना अद्य उक्तं यत् एन् डी ए सर्वकारेण विगतदशवर्षेषु पञ्चविंशतिकोटिजनाः दरिद्रतायाः बहिः निष्कासिताः कांग्रेस दल से वरिष्ठ नेत्र राहुल गांधी आश्वस्त ये यदि तस् दल विजितागमिष्य महिलाना यूना चुते आर्थिक सहायता योजना आरप्य एडमिरल दिनेश कुमार त्रिपाठी त्रिपाठीवर्य अद नौसेना प्रमुखपीन छत्तीसगढ़राज्य बस्तरसभागे न्यूनाति सप्तमाओंवादी आततायीन मरीता भारतस्य ऋतुविज्ञानविभागेन पूर्वभारते मै मासस्य द्वितीयदिनाङ्कं यावत् तीव्रतापतरङ्गस्य स्थितिः निरन्तरं भविष्यति इति पूर्वानुमानं कृतमस्ति अपि च ऐ पी एल् इति क्रिकेट् प्रतिस्पर्धामालिकायाम् अद्य लखनऊ सूपर् जयण्ट्स् अथ मुम्बै इण्डियन्स् दलयोर्मध्ये सङ्घर्षः लखनऊ भविष्यति अथ वार्ताः विस्तरेण प्रधानमंत्री तथा भाजपा दल वरिष्ठ नेता नरेन्द्र मोदी मोदी मोदीसर्कार से दशवर्षाण कांग्रेस शासन से ष्टि वर्षाण अंतर पश्य महाराष्ट्र मधानगरे जनसभा संबोधय स अवदत यदा कांग्रेस शासन काले ये प्रधानमंत्रि स्म ते गरीबी हटाएंगे वाक्यम जपंस्म परन्तु एन् डी विगत दशवर्षेषु पञ्चविंशतिः कोटिजनाः दरिद्रतायाः बहिः निष्कासिताः श्रीमोदी अवदत् यत् द्विशत दशोत्तरद्विशतद्विसहस्रतमे वर्षे प्रायः शतं सिञ्चनपरियोजनानि दशकेभ्यः अवरुद्धाः आसन् तेषु त्रिषष्टिपरियोजनानि एन् डी ए सर्वकारेण निष्पादितानि एनसीपी सी पी प्रमुखस्य शरत्पवारस्य उपरि वाक्प्रहारं कुर्वन् श्रीमोदी अवदत् यत् यदा पवार् महोदयः कृषिमन्त्री आसीत् तदा इक्षोः उचितं देयमूल्यं द्विशतं रूप्यकाणि आसीत् किन्तु एनडीए शासनस्य दशवर्षेषु इक्षोः एफ़् इति मूल्यं प्रति क्विण्टल् परिमितं चत्वारिंशदुत्तरत्रिशतं रूप्यकाणि यावत् वर्धितम् अस्ति कांग्रेस दल से वरिष्ठ नेतालगाश्वस्त यदि तलम विजिस्त आगमिष्य महिला यूना चुके आर्थि सहायता योजना आरप्य अद मध्य प्रदेश भिंड क्षेत्र सभा संबोधय सह आरोपित ये भाजपा दल निर्धन जित विरुद्ध कार्य त्रिपाठी दिनेशकुमिपाठीव अद नौसेना प्रमुख प्रमुखपद स्वीकृतवान् यह आर हरिकुम् उत्तराधिकारी अस्त प्रभारमस्वी नवदिल्ली नगरे पत्रकार सह त्रिपाठी एडमिल अवदत् अवदत समुद्रे संभाव्य विरोधि शांतिपूर्वक निवारिं समुद्रे समाचार युद्धे विजय प्राप्त भारतीय नौसेना सर्वदात्मक सज्जा ठेत तेन सबल यत् यौद्योगिकीना प्रयोगपूर्वक राष्ट्रीय महत्वपूर्ण स्तंभ भूप्वा आत्मनिर्भरता दिशि भारतीय नौसेना सतत प्रयत्न सुदृढ़ीक्य्रिपाठीवर्य पश्चिम नौसेना कार्यक्षेत्र मुख्यध्वजाकारीपेण कार्यकतस्त संचार युद्ध विशेषज्ञ सह नौसेना अग्रपंक्ति संकेत संचार अधिकारी तथा विद्युयुद्धाधेण अनतरच मगदर्शितइल विध्वंसक आई एन एस मुंबई इतना कार्यकारी अधिकारी प्रधान च कार्य कृतवा सह भारतीय नौसेना विनाश किर्च त्रिशूल नौकाना च आसीत एडमि त्रिपाठीवर्य कर्तव्य निष्ठाया अतिशिष्ट सैवापक नौसेनापक विभूषि अस्त संस्कृतवाताया संस्कर मदम इदानम आकाशवाणी तसार्य सम अय कार्यक्रम आकाशवाण्या अंतर्जपटले डल्यू डब्ल्यू डबल्यू डॉट न्यूज ऑन ए आई आर् डॉट जी ओ वी डॉट् इन अथ न्यूज ऑन ए आई आर् चल दूरभाषीयतंत्र अ उपलब्धो भविष्यति ಛತ್ತೀಸಗಢರಾಜ್ಯ ಬಸ್ತರಸಂಭಾಗೇ ನೂನತಿೂನ ಸಪ್ತ ಮಾವವಾತೀನ ಮಾರಿತ ಯು ದೇವೆ ಮಹಿಳಾ ವಿದ್ರೋಹಿಣ್ಯೋ ಅಸ್ತ ಆರಕ್ಷಿ ಕಮಿ ಪ್ರೋತ್ ಸಂಘರ್ಷೋಯ್ ಅಬುಜಮಳ ಕ್ಷೇತ್ರ ವನೇಶ ನಾರಾಯಣಪುರ ಜನಪದ ಅಜಾಯತ ಅದಿ ಸಂ್ಯ ಗುಪ್ತಚರ ಸೂಚನಾ ಆರಕ್ಷಿ ಸಾಫಲಮಿತಿ पश्चिमबंगस्य सन्देशकाले प्रसंगे ये सर्वेऽपि सन्ति तेषां विरुद्धं कठोरकार्याचरणं विधास्यते इति भाजपा वरिष्ठनेत्रा केन्द्रीयमन्त्रिणा श्री अमितशाहेन अवदत् उक्तम् अद्य वर्धमानपुरबा लोकसभाक्षेत्रे जनसभां सम्बोधनं कुर्वन् श्रीशाहः अवदत् यत् पश्चिमबंगदेशे अवैधप्रवेशः महती समस्या अस्ति सः टीएमसी इत्यस्य दलस्य उपरि आरोपं कृतवान् यत् यत् तद्दलं मतदानार्थम् अवैधरूपेण प्रविष्ट विदेशीयानामुपरि निर्भरं भवति स आश्वासनं दत्तवान् यत् भाजपादलं पश्चिमबंगमविकासस्य दृष्ट्या प्रथमक्रमाङ्कस्य राज्यं करिष्यति उच्चन्यायालय सर्वोच्चन्यायालयेन कामुका कुकृत्यपीडितायाः विषयकपूर्वकृतादेशः प्रत्यावर्तितः पूर्वं चतुर्दशवर्षीयायाः कुकृत्यपीडितायाः बालिकायाः प्रायः त्रिंशत् सप्ताहात्मकस्य भ्रूणगर्भस्य समाप्तिः कर्तुम् अनुमतिः प्रदत्ता आसीत् पितृभ्यां तस्याः स्वास्थ्यस्य विषये चिन्ताप्रकटनात् अनन्तरम् उक्तनिर्णयः स्वीकृतः अस्ति भारतस्य मुख्यन्यायाधीशौ डी वाई चन्द्रचूडः जेबी परदीवालश्च बालिकायाः सह संवादं कृत्वा बालिकायाः रुचिः सर्वोपरि इति विचार्य स्वनिर्णयं परिवर्तितवन्तौ विनय विदेशसचिवः विनयः क्वात्र हा। अद्य नवदिल्लीनगरे संयुक्त अरब अमीरातस्य सहकार अन्ताराष्ट्रियसहकारमन्त्रिणा रीम अल हाशिमी इत्यनेन सह मिलितवान् अस्मिन् सत्रे तौ बहुपक्षीय द्विपक्षीय विस्तृत समीक्षां कृतवन्तौ अथ भारत संयुक्त अरब अमीरातयोः व्यापकरणनीतिकसहभागितायाः प्रगाढीकरणार्थं करिष्यमाण उपायानां विषये अपि चर्चां कृतवन्तौ बाह्य बाह्यमणिपुरसंसदीयनिर्वाचनक्षेत्रस्य षड् मतदानकेन्द्रेषु पुनर्मतदानम् अभवत् अतः पूर्वं निर्वाचनप्राधिकारेण मणिपुरे अद्य बाह्यमणिपुरसंसदीयक्षेत्रस्य षड् मतदानकेन्द्रेषु पुनः मतदानं कर्तुं सर्वाणि मापनानि स्वीकृतानि मतदानम् अद्य प्रातः सप्तवादनतः आरब्धमासीत् विश्वविद्यालय अनुदान आयोगस्य राष्ट्रियपात्रतापरीक्षा पात्रता परीक्षा यूजीसी नेट इति साम्प्रतं जून मासस्य अष्टादशदिनाङ्के आयोजयिष्यते पूर्वं इयं परीक्षा जून् मासस्यैव षोडशदिनाङ्के निर्धारिता आसीत् विश्वविद्यालय अनुदान आयोगेन अभ्यर्थिनां प्राप्तप्रतिपुष्टिप्रक्रियानन्तरम् अयं निर्णयः स्वीकृतः इयं परीक्षा एकस्मिन्नेव दिवसे ओएमआर एम् आर् पद्धत्या भविष्यति प्रधानमंत्री नरेंद्र मोदी श्री गुरु वर्यस्य प्रकाश पर्वणि सश्रद्धम अनमतत्न सामाजिक प्रसार तंत्र जाले प्रसारिते संदेशे श्री मोदी भणित यक्ष जना साहस कृणा निस्वाता अवतरूपेण तस्ट क्वेश्च प्रधानमंत्रि प्रोक्त एकस्य मार्गदर्शकस्य जीवन एकदर्शक करोति तेन अग्रे उक्तं यत् श्रीतेगबहादुरवर्यस्य न्यायं प्रति सर्वजनानाम् अधिकारक्षं प्रति च सदृढा प्रतिबद्धता तस्य महानतायाः प्रमाणमस्ति प्रधानमन्त्रिणा उक्तं यत् अत्याचार उत्पीडनयोः साम्मुख्यं तेन निर्भीत्या निष्पक्षतया च कृतम् అంతరాష్ట్రీయ సంఘేన పాకిస్తాన్ దేశాయ దశమలవ ఎక్కుర డాళర్మితం రుణం అనుమోదమస్ భారత ఋతు విభాగేన పశ్చిమబంగ ఓడిశా బిహార ఝార్ఖండ్ సహత పూర్వ భాగేషు మై మాసం యావత్పతరంగతీవ తాపతరంగ స్థితి నిరంతరం భవిష్యతి భవిష్యతిర పూర్వానుమానం కృతమస్తి దక్షిణ భారత कचिथ भागेश उष्ण आर्द्रवायुता उष्ण तरंगा प्रचल इंडियन प्रीमियर लीग इख्या क्रिकेट् प्रतिस्पर्धायां लखनऊ सुपर जॉयट्स अथ मुंबई इंडियन दलों मध्य संघर्ष लखनऊ नगर से क्रिकेट् क्रीडांगणे साय साद भविष्य